नमो नमः। इदं मैत्री संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। प्रधानमन्त्री श्री नरेन्द्र मोदी सद्य सम्पन्नायाः नेदरलैंड देशस्य यात्रायाः उल्लेखं कृत्वा अवदत् यत् तत्रत्यया शासनसंस्थया चोलकालीनाः ताम्रपट्टिकाः भारतदेशाय प्रत्यर्पिताः। आकाशवाण्याः मन की बात कार्यक्रमे श्री मोदी अवोचत् यत् एतेन विश्वव्यापिनः तमिल समुदायस्य मध्ये विशेषः उत्साहः वर्तते। सः अवदत् यत् एताः पट्टिकाः चोल साम्राज्यस्य सामुद्रिक शक्तिं दक्षिणपूर्व एशिया देशैः सह तेषां सम्बन्धान् च प्रदर्शयन्ति। प्रधानमन्त्री अवदत् यत् भारत प्रशासनं राष्ट्रस्य अमूल्य रिक्तानां संरक्षणार्थं निरन्तरं प्रयतते। सः प्रोक्तवान् यत् ज्ञानभारतम् अभियानेन छत्तीसगढ़ राज्यस्य मल्हार क्षेत्रे षष्ठ-सप्तमयोः शताब्द्योः पाण्डुवंशस्य महर्षेः बलार्जुनस्य सम्बन्धाः दुर्लभाः तिस्रः ताम्रपट्टिकाः अपि प्राप्ताः। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना देशवासिनः वर्तमाने भीषण ग्रीष्म ऋतौ अत्यधिकं सावधानता धारयितुं प्रशासनेन प्रदत्तानां निर्देशानां पालनं च कर्तुं प्रार्थिताः। आकाशवाण्याः मन की बात कार्यक्रमे सः जनान् पर्याप्त मात्रायां जलपानं कर्तुं तथा सूर्यतापात् रक्षणोपायान् स्वीकृत्य एव गृहात् बहिर्गन्तुं परामर्शम् अददत्। प्रधानमन्त्री अवदत् यत् ग्रीष्मतापात् रक्षणं प्राप्तुम् आमपन्नं तक्रं सत्तुपेयं बेलपन्नं पानकं नीरमोर् सोल्कडी चेत्यादीनां सेवनं हितकरम् अस्ति। सः उक्तवान् यत् एते पेयपदार्थाः एक भारत श्रेष्ठ भारत इति भावनां प्रदर्शयन्ति तथा तेषु पूर्वजानाम् अनुभवः निहितः अस्ति। प्रधानमन्त्री रांची नगरे आयोजितायाः राष्ट्रिय वरिष्ठ क्रीडा संघ प्रतियोगितायाः अपि चर्चाम् अकरोत्। अस्यां प्रतियोगितायां प्रायः 800 क्रीडकाः भागं गृहीतवन्तः। श्री मोदी गुरिन्दर वीर सिंहः विशाल टीके तेजस्विना शंकरः देवमीणा कुलदीप कुमारः चेतेत्येभ्यः अभिनन्दनम् अयच्छत्। प्रधानमन्त्री उत्तर प्रदेशस्य एकस्मिन् कुल्यां गंगा डॉल्फिन प्राणिनः रक्षण सम्बन्धस्य लघु चलच्चित्रस्यापि उल्लेखं कृतवान्। तेन उक्तं यत् नमामि गंगे अभियानस्य अन्तर्गतं निर्मिता भारतस्य प्रथमा गंगा डॉल्फिन उद्धार एम्बुलेन्स् अस्मिन् कार्ये महत्वपूर्णां भूमिकां निर्वहति। श्री मोदी अवदत् यत् गंगा डॉल्फिन संरक्षणेन नद्याः जैव विविधतायाः तथा अमूल्याः प्राकृतिक धरोहराः संरक्षणमपि भवति। नूतन सीडीएस इति प्रमुखः रक्षाध्यक्षः लेफ्टिनेंट जनरल एनएस राजा सुब्रमणिः उक्तवान् यत् चिन्तने कर्मणि च नवोन्मेषः सैन्य सामर्थ्यानां विकासं त्वरितं करिष्यति। देशस्य नूतनस्य प्रमुख रक्षाध्यक्षस्य पदं स्वीकृत्य वार्ताहरैः सह संवादे जनरल सुब्रमणिः अवदत् यत् सशस्त्रबलानि राष्ट्रहितरक्षणे निरन्तरं व्यावसायिकं कार्यसञ्चालन सम्बद्धं निर्णायकं च प्रदर्शनं विहितवन्तः। केन्द्रीय माध्यमिक शिक्षा परिषदा उक्तं यत् स्वस्य सेवा प्रदातुः ऑनमार्क पोर्टल इत्यस्यान्तर्गताः ये दोषाः अधुना सार्वजनिकरूपेण आगताः तेषां विषये सा सावधानतया निरीक्षणं करोति। एडमिरल कृष्ण स्वामीनाथन नौसेनायाः 27तमेन प्रमुखत्वेन पदभारं स्वीकृतवान्। असौ एडमिरल दिनेश के त्रिपाठी इत्यस्य उत्तराधिकारी अभवत्। एडमिरल स्वामीनाथेन उक्तं यत् नौसेना समाह्वानपूर्णे जटिले अनिश्चिते च वातावरणे सक्रियरूपेण कार्यं कर्तुं प्रवृत्ता अस्ति। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः अवोचत् यत् अमेरिका इरानेन सह परमाणुसन्धेः सन्निकटः वर्तते। तथापि तेन सञ्चेतितं यत् यदि संवादो विफलः भवेत् चेत् सैन्यकार्याचरणस्य विकल्पः अपि तत्परः स्यात्। श्रीमता ट्रम्पेन उक्तं यत् इरानाय कदापि परमाणुवस्त्र निर्माणानुमतिः नैव प्रदास्यते।
आश्वासितं यत् सन्धिः जाते सति होर्मुज् जलडमरुमध्ये इत्येतत् शीघ्रम् उद्घाटयिष्यते इति वार्ताः। धन्यवादाः।